ॐ करालवदनं घोरं मुक्तकेशिं चतुर्भुजं कालिकं दक्षिणं दिव्यं मुण्डमालाविभूषितं शब्दच्छिन्नशिरः खड्गवामार्धोर्धकराम्बुजम् अभयं वरदं चैव दक्षिणोर्धपाणिकं महामेघप्रभां श्यामं तथाच्वैव दिगम्बरीं कण्ठावशक्तमुण्डालिगलरुधिरचर्चितं कर्णावतं शतानीकोशवजुग्मभयानकं घोरदष्टङ्करालस्यं पीनन्नतपयोधरं शभानङ्करसंह्यातैक्रीतकाञ्चीं हसनमुखीं शक्तिद्वयकलदक्तधराविस्फुटितीनानं घोरडावां महारद्रिं शशनलयवासिनीं वलार्कमण्डलाकारो लोचनत्रितयान्वितं दन्तरां दक्षिणां व्यापी मण्डालम्बिकजच्वयां सवरूपमहादेवो हृदयपरिसंस्थितं शिवावि घोरडावावि चतुर्दिक्षु समन्वितं महाकालेन समं विपरीतरतातुरं शूकप्रसन्नवदनं श्रीरास्यं स्वरैरुहम् एवं संचिन्तयति कालीं धर्मकामार्थसिद्धिदाम्।